आपः सृजन्तु स्निग्धानि चिक्रीतवस मे गृहे। नि च देवीम् मातरम् श्रियम् वासय मे कुले। आर्द्राम् पुष्करिणीम् पुष्टिम् सुवर्णाम् हेममालिनीम् सूर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावह। आर्द्राम् यः करणीम् यष्टिम् पिङ्गलाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावह। ताम् महावह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् प्रभूतम् गावो दास्योऽश्वान् विन्देयम् पुरुषानहम्। यः शुचिः प्रयतो भूत्वा जुहुयालाज्यमन्वहम्।